नमस्सर्वेभ्यः। लघुसिद्धान्तकौमुद्याः अस्मिन् वर्गे सर्वेषां स्वागतम्। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। वृद्धिरादैश्च अदेङ् गुणः इको गुणवृद्धि न धातुलोप आर्धधातुके ङिति च दीधीवे वीटां हलोऽनन्तराः संयोगः मुखनासिकावचनोऽनुनासिकः तुल्यास्य प्रयत्नं सवर्णं नाज्झलौ ईदूदे द्विवचनं प्रगृह्यम् अदसोमात् शे निपात एका जनाङ् ओत् सम्बुद्धौ शाकल्यस्येतावनार्षे उञः ऊ ईदूतौ च सप्तम्यर्थे दाधाघ्वदाप् आद्यन्तवदेकस्मिन्। लघुसिद्धान्तकौमुद्याः अच्सन्धिप्रकरणस्य अन्तिमः भागः अस्मिन् अध्याये अस्माभिः अधीयमानः अस्ति। तत्र पररूपसन्धेः सूत्राणि वार्तिकञ्च अस्माभिः दृष्टानि। एङि पररूपम् इति पररूपसन्धिविधायकं प्रमुखं सूत्रम्। अवर्णान्तात् उपसर्गात् एङादौ धातौ परे पररूपम्। यत्र एकारः अस्ति तत्र एकारः, यत्र ओकारः अस्ति तत्र ओकारः आदेशः भवति इति सूत्रस्य अर्थः। प्र एजते प्रेजते, उप ओषति उपोषति इति उदाहरणानि भवन्ति। अत्र एकम् अंशं ज्ञापयितुमिच्छामि। यत्र वयम् एकारादि ओकारादि इति वदामः तत्र दृश्यमाने धातुरूपे एकारः ओकारो वा आदिः अस्ति वा इत्येव चिन्तनीयम्। मूलधातुः कीदृशः इति न द्रष्टव्यम्। यथा उष धातुः अस्ति तत्र धातुरूपम् अस्ति ओषति इति। तत्र इदानीं वयं सन्धिं यदा कर्तुम् इच्छामः तदा इदमेव द्रष्टव्यम्। मूलतः किमासीत् इति चिन्तनीयं नास्ति। इदानीं तत्र ओकारः अस्ति वा इत्येव प्रश्नः। तत्र वस्तुतः अत्र धातुत्वम् अस्माभिः स्थानिमद्भावः इत्यस्ति आनीयते, अतः अयं धातुः अस्ति ओकारादिः अस्ति इत्येव। एवमेव पूर्वं यथा इदानीम् अभ्यासे कश्चित् प्रश्नः आसीत्, एठ इति धातुः वस्तुतः सः एकारादिः, तस्य लङ्लकाररूपं तु ऐठत इति भवति। तत्र इदानीं यद्यपि मूलधातुः एकारादिः, सन्धिं यदा वयं कुर्मः प्र ऐठत अथवा उप ऐठत इति, अत्र तु एङादित्वं नास्ति। ए ओ इत्येव ऐकारः अस्ति इत्यतः अत्र पररूपं न भवति। वृद्धिरेचि इत्यनेन वृद्धिः एव भवति इति स्मर्तव्यम्। एङादौ धातौ इत्युक्ते अत्र यः दृश्यते स एव धातुः इत्येव तात्पर्यम्। अग्रे गच्छामः। अग्रिमं पररूपम् अस्माभिः दृष्टं शकन्ध्वादिषु पररूपं वाच्यम् इति। शकन्ध्वादिः इति कश्चित् गणः वार्तिककारेण दत्तः। तस्मिन् गणे ये शब्दाः पठिताः सन्ति वार्तिककारेण तेषां सिद्धौ पररूपं भवति इति ज्ञातव्यम्। तत्र के शब्दाः सन्ति इति दृष्टं। केचन शब्दाः अर्थविशेषे एव पररूपं प्राप्नुवन्ति, अन्येषु अर्थेषु सामान्यतः सन्धिः भवति। सीमन्तः सीमान्तः, सारङ्गः साराङ्गः इत्यादिषु। अपि च
अयङ्गणः आकृतिगणः इत्युच्यते, येन तत्सदृशाः शिष्टप्रयुक्ताः शब्दाः अपि शकन्धादिगणे सन्ति इति मत्वा तत्र पररूपं वक्तुं शक्यते। अस्तु, इदं सर्वं जातम्। अग्रिमं सूत्रमासीत् ओमाङ्गोश्च इति। ओमि आङि च आत्परे पररूपम् एकादेशः स्यात् इति सूत्रार्थः। आत् ओमि आङि, ओम शब्दः, आङ् इति उपसर्गः, प्रपरा अपसम् इत्यादि प्रादिः वस्तुतः अपसम् अनु अव निस् निर् दुस् दुर् वि आङ् इत्यस्ति। प्रयोगे आ इति श्रूयते। वस्तुतः मूलतः तत्र कश्चिन् ङकारः आसीत् हलन्त्यम् इति, तस्य ङकारस्य इत्संज्ञा भवति, स च लुप्यते, अतः आगच्छति इत्यादिषु यः आ इति श्रूयते स एव आङ् भवति। तस्मिन् परे अपि पररूपं भवति इति सूत्रस्य आशयः। पूर्वपरयोः पररूपं। तत्र ओम शब्दस्य उदाहरणमासीत् शिवाय ओम इत्यत्र शिवायोम इति ओकारः भवति। एहि इत्यत्र आङ् विषये तु अस्माभिः किं दृष्टं, यत्र एकादेशः अस्ति, एकः पूर्वपरयोः इत्यनेन एकादेशः, तत्र सः एकादेशः पूर्वस्य अन्तवद् भवति, परस्य आदिवद् भवति इति वयं दृष्टवन्तः, येन अत्र ए आ इहि, तत्र इहि इति धातुरूपम्, आङ् इति उपसर्गः, तयोः गुणसन्धिः भवति चेत् एहि इत्यस्ति। अत्र ए इति यः अस्ति सः आङ् उपसर्गः इत्येव अस्माभिः स्वीक्रियते। अतः अन्तवद्भावम् आश्रित्य अत्र आङ् उपसर्गः अस्ति इति मत्वा वयम् आङि परे, अयमेव आङ् इति विचिन्त्य तस्मिन् परे पररूपं कृत्वा शिव एहि शिवेहि इति रूपं साधयामः। अत्र केनचित् प्रश्नः पृष्टः, बहु उत्तमः प्रश्नः, सम्यक् अवगन्तव्यं। तत्र अत्र ओमाङ्गोश्च इत्यत्र प्रश्नं पठामि। So we for the clarification given now, which was regarding the एङि पररूपम् इत्यत्र पूर्वं किमासीत् इति न द्रष्टव्यम्, इदानीं यः वर्णः अस्ति स एव इति. So we apply antadivacha and go to previous form. How do we distinguish इति प्रश्नः। तदेव अत्रापि उच्यते. See, the basic principle in Vyakarana is when we are going back, that is yata evam atideshah kriyate, पूर्वतन धर्मस्य अतिदेशः यदा क्रियते तत्र तत्र विद्यमानः वर्णः न आनीयते, केवलं तस्य धर्मः एव आनीयते. Even there and here it is both the same. Here we are not bringing an akara, right? We are not saying this is a. यदा पररूपं क्रियते तदा किं क्रियते अस्माभिः, ए शिव एहि इत्यत्र पररूपे we are not changing the letter which is currently present. Shiva ehi ityukte, we are not saying I will make this a as a. I am saying I am considering this as ang upasarga, but I am still seeing an a, and when I do a pararupa I do an a as the adesha, not the a. So the earlier letter itself will not come. It is the same thing in Engi Pararupam also. After yetha becomes aitha, this is still a dhatu. The earlier property of being a dhatu is carried over, just like here. That is exactly what is shown here. The property of being a dhatu can be carried over.
The property of being an upasarga, ang upasarga, can be carried over, but the exact letter will not be brought about. When I am seeing I cannot say this is eng by saying it was eng earlier. So here also I will not say this is akara. This is not akara. This is not the letter a. It is only we are identifying it as coming from the ang upasarga. उभयत्रापि प्रायः सर्वत्र व्याकरणे सा एव नीतिः. तत्र विद्यमानः वर्णः यः अस्ति स एव वर्णः भवति. पूर्वं विद्यमानः कश्चित् धर्मः. When I say dharma, it means an attribute, some property only we are bringing in. We are not bringing in the actual letter. अत एव उभयत्रापि समानं तत्. अत्रापि अस्माभिः आकारः न आनीयते, अपि तु आङ् रूप उपसर्गः इति धर्मः एव आनीयते. अयमेव आङ् इति मत्वा अत्र एकारः आदेशः क्रियते. अत्रापि अयमेव धातुः इति वयं वदामः, किन्तु तत्र एङ् नास्ति. एङादि धातुः अपेक्षते, अत्र एङ् नास्ति, अतः पररूपं न भवति. अयं धातुरेव. धातुत्वरूपः धर्मः भवति, उपसर्गत्वरूपः धर्मः भवति, सः वर्णः अत्र न भवति इत्यर्थः. अवगतमिति मन्ये. अयं व्याकरणस्य कश्चित् मूलभूतः अंशः. यथा यथा वयं अग्रे गच्छामः इतोपि सम्यक् अवगम्यते. So what I am saying here is, I'll just explain again. When I say ehi, it means this a, which is the ekadesha, it can bring in the attribute of being an upasarga from the previous stage, or it can bring over the property of being a dhatu from the previous stage, but what is a will remain a. If I want to do a pararupa, I will take this a and make it a pararupa. I will not say this is a, or I am not saying this is e. I am saying this is a dhatu and I am saying this is an ang upasarga. There is a huge difference. It is not the letter which is getting changed back. The letter we have already changed. I am only saying some properties are being inherited from the previous stage to the next stage. Astu, agre gacchamaha. Shiva ehi ityatra avarnaha आङ् उपसर्गः इति मत्वा अत्र पररूपं क्रियते. शिवेहि अकार एकारयोः स्थाने एकारादेशः भवति. अत्र मया प्रश्नः पृष्टः आसीत्. अत्र तु वयं आङ् अस्ति इति मत्वा ओमाङ्गोश्च इत्यनेन पररूपं कुर्मः. यत्र तु साक्षात् आ इति उपसर्गः एव अस्ति, यथा आगच्छ, शिव आगच्छ इत्यस्ति चेत् अत्र किं भवति इति प्रश्नः कृतः आसीत्. तदर्थं उत्तररूपेण सम्भाषणसन्देशस्य लेखस्य लिङ्क् अपि दत्तं. पञ्चमाध्यायस्य सर्वाणि करपत्राणि. So for everybody's information, the complete handouts, exercises and everything related to 5th chapter have been updated today in the portal. So panchamadhyayasya यः पाठः अस्ति ततः प्राप्तुं शक्यते. मया ईमेल द्वारा अपि सर्वेभ्यः प्रेषितं. यदि ईमेल न प्राप्तं कृपया अस्माकं कोर्स पेज यदस्ति तत्र दत्वा तत्र गत्वा तत् प्राप्नुवन्तु. तत्रैव इदमपि लभ्यते. The links are also there in the slide itself. So the slides which I used for last class. अतः कृपया जालस्थानं गत्वा तत्र अस्माकं कोर्स पेज मध्ये पञ्चमाध्यायस्य सर्वाणि करपत्राणि लभ्यन्ते. यैः न प्राप्तं, you can go there and download. So this is the 5th chapter. अच्सन्धि प्रकरणे पररूप सवर्ण दीर्घ पूर्वरूप सन्धयः प्रकृतिभावः. अत्र
त्रीणि अपि सन्ति complete handout with note space, without note space and exercises. Okay, so tatraiva link api labhyate. कृपया तत् पठित्वा अग्रिम वर्गे ये वक्तुम् इच्छन्ति ते मां सूचयन्तु. Okay. So atra why can A not be seen as a dhatu here? Tena asmabhihi sadhaniyam vishishya kimapi nasti. So sarvamapi vyakaranashastre lakshyam anusritya bhavati. Atra lakshye idam dhatuhu api asti, ang api asti. Tatra angtvarupam dharmam ashritya asmabhihi pararupam kriyate. यदि धातुत्वम् अस्ति तर्हि तत्र विशिष्य किमपि न प्राप्नोति. रूपं प्रयोगम् आश्रित्य अस्माभिः अत्र अन्तवद्भावम् आश्रित्य तत्र आङ् रूपः उपसर्गः अस्ति इति ज्ञात्वा तत्र पररूपं क्रियते. अग्रे गच्छामः. अद्यतनः पाठः सवर्णदीर्घः. अद्यतनपाठः वस्तुतः प्रायेण सरलः, यतोहि सवर्णदीर्घसन्धेः अपि एकमेव सूत्रमस्ति. पूर्वरूपसन्धेः अपि एकमेव सूत्रमस्ति. तत्र गमनात् पूर्वम् एकस्य प्रश्नस्य उत्तरं दातुम् इच्छामि. Without knowing dhatu forms in detail, how can one make out if there was an akara upasarga originally? One may think that there is no akara upasarga and apply the wrong sutra. Quite possible. See, the Ashtadhyayi or the Ashtadhyayi basically was not meant to teach, right? So tatra yada saha व्यवस्थां सूत्राणि निर्माति तत्र सम्पूर्णस्य भाषा प्रपञ्चस्य एकां व्यवस्थां कल्पयितुमेव पाणिनेः प्रयत्नः. अतः यदि बहुत्र एवं भवति, यदि धातुरूपाणि न ज्ञायन्ते तर्हि एङि पररूपम् इति सूत्रं ज्ञातुं न शक्यते, ओमाङ्गोश्च इति न शक्यते. तत्सर्वं ज्ञायते इति मत्वा एव पाणिनिना सूत्राणि निर्मितानि. तत्र पाठनदृष्ट्या इत्युक्ते when we say from known to unknown इति यद् भवति तत्तु न भवति अष्टाध्याय्याम्. अत एव तावतां व्याख्यानानाम् अपेक्षा भवति. विशिष्य लघुसिद्धान्तकौमुद्यादि ग्रन्थानां प्रणयनमपि तदर्थमेव अस्ति, येन वयं we can start somewhere and enter into the world of grammar. So the sutras and the structure where take a lot of things as granted. They assume you know the language. अतएव पाणिनेः व्याकरणस्य अध्ययनार्थमपि भाषाज्ञानं किञ्चित् अपेक्ष्यते. सर्वथा भाषाज्ञानं नास्ति चेत् तत्र व्याकरणस्य अध्ययनं कर्तुं न शक्यते. ओके, इतोपि केचन प्रश्नाः सन्ति, किन्तु अन्ते अहं स्वीकर्तुम् इच्छामि, यतोहि अद्यतनपाठः नैव प्रारब्धः. सवर्णदीर्घसन्धिः पूर्वरूपसन्धिः. तत्र 5 स्वरसन्धयः अस्माभिः अधीताः सन्ति. इदानीं 6ठः सवर्णदीर्घसन्धिः अस्ति. अकस्सवर्णे दीर्घः इति सूत्रं बहुवारं श्रुतं, तस्मात् परिचितम् अपि इदं सूत्रं, सरलमपि. अकः सवर्णे अचिपरे पूर्वपरयोः दीर्घः एकादेशः स्यात् इति सूत्रार्थः. तत्र इको एणचि इत्यतः अचि इति अनुवर्तते. संहिताधिकारः एकः पूर्वपरयोः इत्यप्यधिकारः. सवर्णदीर्घः आदेशः अत्र यणः गुणस्य च अपवादत्वेन विधीयते. इदम् अस्माभिः गत अध्याये एव दृष्टम्. अकारः अकारः इत्यंशे गुणसन्धेः अपवादः. अवर्णाद् अचिपरे गुणः तं बाधित्वा सवर्णे अचिपरे दीर्घः विधीयते. इक्
इ उ ऋ लृ एतेषां विषये तु इको एणचि इति प्राप्तं यणादेशं बाधित्वा अनेन दीर्घः विधीयते। तत्र अत्यन्तं सरलम्। अकः इति पञ्चमी, सवर्णे अचि इति सप्तमी। सो अकः सवर्णे अचि परे पूर्वपरयोः दीर्घः आदेशः भवति इति। अकः सवर्णे अचि दीर्घः. So all this is pretty obvious by now. अक् अ इ उ ऋ लृ सर्वत्र अविधीयमानत्वात् अणुदित्सवर्णस्य चाप् प्रत्ययः। सो ह्रस्वः दीर्घः वा अकारः इकारः इत्यादि सवर्णे अचि परे। सवर्णम् इति संज्ञा, तुल्यास्य प्रयत्नं सवर्णम् इत्यनेन, अतः सवर्णे अचि परे दीर्घः आदेशः भवति। दीर्घः इत्यपि संज्ञा, ऊकालो ह्रस्वदीर्घ प्लुतः। उश्च ऊश्च ऊश्च वः वाम कालः इव कालः यस्य सः अच् क्रमात् ह्रस्वदीर्घ प्लुतसंज्ञः स्यात् इति सूत्रार्थः आसीत्। दीर्घः तस्य स्वरस्य दीर्घः आदेशः भवति। तत्र कः दीर्घः इति चेत् तस्य इव दीर्घः आन्तरतम्यात्। अवर्णाद् अवर्णे परे आकारः, इवर्णाद् इवर्णे परे ईकारः, उवर्णाद् उवर्णे परे ऊकारः। ऋ ऋ लृ एतेषां सर्वेषां परस्परं सावर्ण्यम् अस्ति। ऋ लृ वर्णयोः मिथः सावर्ण्यं वाच्यम् इति। अतः यः कोऽपि वर्णः अस्ति चेत् दीर्घः ऋकारः आदेशः भवति। लकारः नास्ति, लकारस्य दीर्घः नास्ति, अतः दीर्घः ऋकारः एव आदेशः भवति। These are very rare. यतोहि लकारस्य प्रसक्तिरेव अत्यन्तं न्यूनतया भवति। उदाहरणानि दैत्य अरिः। दैत्य इत्यत्र अकारः अक् वर्णः, अग्रे अकारः सवर्णः अच्। अकः सवर्णे अचि परे दीर्घः आकारः आदेशः भवति। दैत्यारिः इति रूपं भवति। एवमेव अन्यानि उदाहरणानि। प्रायः सन्धिषु अत्यन्तं ज्ञातः परिचितः अयं सन्धिः। श्री ईशः श्रीशः, उभयोः ह्रस्वे अपि दीर्घः आदेशः, उभयोः दीर्घत्वे अपि दीर्घः एव आदेशः। Always the adesha is a दीर्घ. So दैत्यानाम् अरिः दैत्यारिः विष्णुः इत्यर्थः। श्री ईशः श्रीशः सोऽपि विष्णुरेव। श्रीः नाम लक्ष्मीः, तस्याः ईशः। विष्णु उदयः विष्णूदयः। विष्णोः उदयः उन्नतिः, the rise of विष्णु इत्यर्थः। होतृ ऋकारः, होतृ शब्दस्य यः ऋकारः सः, अथवा होता, होता इति यज्ञस्य ऋत्विक्षु अन्यतमः भवति, तस्य ऋकारः इत्यर्थः। ऋ ऋ दीर्घः ऋकारः होतृकारः इति शब्दः भवति। यदि अत्र होतृ लकारः इत्यस्ति तर्हि अपि होतृकारः इत्येव भवति। अत्र सवर्णदीर्घे कृते ज्ञातुं न शक्यते। सो होतृकारः इति दीयते चेत् होतृ ऋकारः, होतृ ऋकारः, होतृ लकारः इति त्रयमपि वक्तुं शक्यते एव। प्रसङ्गं दृष्ट्वा करणीयं भवति। तावदेव सवर्णदीर्घसन्धौ, अन्यत् किमपि नास्ति। So it's a very simple sandhi with a very simple सूत्र। सवर्णदीर्घसन्धौ स्थानिनः निर्देशः कथम्? अकः इत्येव अस्ति किल। पञ्चमी यथा सर्वेषु एकादेशसन्धिषु पूर्वः परः अकः इति पञ्चमी, सवर्णे अचि इति सप्तमी। अतः उभयोः पूर्वपरयोः स्थाने दीर्घः आदेशः भवति इत्यर्थः।
लकारात् लकारे परे अपि ऋकारः भवति वा इति प्रश्नः। ल प्लस् ल इत्यस्ति चेत् थियोरेटिकली भवति इत्येव उत्तरं, किन्तु तादृशाः शब्दाः न सन्ति इति मन्ये। सो अस्य सूत्रानुगुणं तु तदेव भवति, लकारात् लकारे परे दीर्घः भवति, ऋकारः दीर्घ ऋकारः एव भवति। प्लुतस्य विषये कैश्चित् पृच्छ्यते, अग्रे पश्यामः प्लुतस्य विषये किं भवति इति। अस्मिन्नेव अध्याये अन्ते जानीमः। प्लुतस्य प्रसक्तिः न भवति इति उत्तरं। प्लुतस्य सन्धिः न भवति। यत्र प्लुतः अस्ति तत्र प्रकृतिभावः विधीयते, अतः प्लुतस्य अज्वर्णे परे सन्धिः निषिध्यते। So if there is a pluta, it will not undergo a sandhi optionally. इत्युक्ते प्लुतः एव विकल्पः। प्लुतः अस्ति चेत् सन्धिः न भवति, नो चेत् सन्धिः भवति इति प्लुतानां विषये वयम् अग्रे जानीमः। अच्सन्धिषु अन्तिमः सन्धिः अस्ति पूर्वरूपसन्धिः। एङः पदान्तादति इति सूत्रम्। एङः पदान्तात् अति, सो पदान्तात् एङः अति परे पूर्वरूपम् एकादेशः स्यात् इति सूत्रार्थः। अमिपूर्वः इति सूत्रात् पूर्वः इति अनुवर्तते। अन्यानि सर्वाणि पदानि अत्रैव सन्ति। पदान्तादेङः अति परे, पररूप पूर्वरूप आदेशः अनेन सूत्रेण विधीयते। कस्य अपवादः इति चेत् यान्तवान्तादेशसन्धेः अपवादः। किमर्थं? यत्र एङ् एकारः ओकारो वा अस्ति, एचः अचि परे किं भवति? पो अनः पवनः इत्यादिषु यथा तथा अत्र यान्तवान्तादेशसन्धेः एचोयवायावः इत्यस्य प्रसक्तिः। एचः अचि परे, सो दिस् इस् अ सबसेट ऑफ दैट। सामान्यतः एज् वर्णः अस्ति, एच् प्लस् अच् इत्यत्र एचोयवायावः इत्यनेन यान्तवान्तादेशसन्धिः प्राप्नोति। तस्य अन्तः किमस्ति? पदान्तः एङ् इति, इट्स् अ स्मॉल टेरिटरी विदिन्। पदान्तः एङ् प्लस् ह्रस्व अकार। अति इत्यत्र तपरकरणम् अस्ति, तपरस्तत्कालस्य इत्यनेन ह्रस्वः अकारः एव भवति, अतः अयम् अपवादः भवति अयादिसन्धेः। एङः पदान्तात् इति उभयं पञ्चमी। पदान्ते यत्र एङ् वर्णः अस्ति तस्माद् अति परे, अति इत्यत्र अत् शब्दस्य सप्तमी विभक्तिः। अत् इति तपरः अकारः, तपरस्तत्कालस्य इत्यनेन ह्रस्वस्य इव ग्रहणं भवति। पूर्वपरयोः एकः पूर्वः, यथा पररूपसन्धौ परः वर्णः आदेशः भवति, अत्र पूर्वः आदेशः भवति। पदान्तादेङः अति परे, पूर्वपरयोः एकः पूर्वः। पूर्वः नाम एकारः अथवा ओकारः। पूर्वम् एकारः अस्ति चेत् एकारः, ओकारः अस्ति चेत् ओकारः आदेशः भवति। पदान्ताद् एङः, ए ओङ् इति प्रत्याहारः सुप्तिङन्तं पदम् इति पदसंज्ञा अधीता। अति परे, अत् इत्यत्र ह्रस्व अकारः, तपरकरणात् पूर्वः आदेशः भवति। सो पदान्तः एकारः, तस्मात् ह्रस्व अकारे परे एकारः उभयोः स्थाने आदेशः। पदान्ताद् ओकारात् ह्रस्व अकारे परे ओकारः उभयोरादेशः। हरे अव इत्यस्ति।
हरे इत्यत्र एकारः, हे हरे इति संबोधनम्, अतः पदान्ते एकारः एङ् वर्णः अस्ति। अव, अव इति अव धातोः लोट् लकारे मध्यमपुरुषे एकवचनम्। अवतु, अवतात्, अवताम्, अवन्तु, अव। त्वं मां रक्ष इत्यर्थः, हे हरे मां रक्ष। हरे इति पदान्ते एङ् ह्रस्व अकारः अग्रे अस्ति, अतः एकारः आदेशः भवति। एकार अकारयोः स्थाने एकारः, हरेव इति रूपम्। अत्र प्रायः बहूनां महान् भ्रमः भवति अत्र अवग्रहः तस्य विषये। सो तत्र उच्चारणे एकारः एव अस्ति, तत्र हरे अव इति अकारस्य उच्चारणं नैव भवति, केवलम् एकारः एव, अकारः नास्ति, हरेव इत्येव उच्चारणम्। अपि च तत्र अवग्रहचिह्नम् इति यदस्ति, तत्र द एस् मार्क्, तस्य नाम उच्यते अवग्रहः इति। तत्तु निश्चयेन लेखनीयम् इति कोऽपि नियमः नास्ति। आधुनिकलेखनपद्धतौ बहुत्र एवं हरेव इति लिखन्ति, किन्तु तथैव लेखनीयम् इति नियमः नास्ति। वस्तुतः पूर्वतनकाले अवग्रहस्य लेखनं नासीत्, लेखनमपि नास्ति, उच्चारणमपि नास्ति, हरेव इत्येव। तत्र के वर्णाः सन्ति इति चेत् हकारः, अकारः, रेफः, एकारः, वकारः, अकारः तावदेव अस्ति। पूर्वम् अकारः आसीत्, इदानीं तु नास्ति। अवग्रहचिह्नः प्रसिद्धः अस्ति, लेखितुं शक्यते, एषु दिनेषु तत्तु स्वीक्रियते। केचन विद्वांसः साम्प्रदायिकाः तु अवग्रहलेखनं दोषाय इति वदन्ति। वस्तुतः संस्कृतभाषायां सर्वेषां पङ्क्चुयेशन् मार्क्स् इति यदुच्यते तत् सर्वमपि पूर्वकाले नासीत्। इन्वर्टेड् कामा वा भवतु, दण्डः, दण्डं विहाय कामा, फुल् स्टाप्, पायिण्ट् इत्यादि केऽपि एते सर्वे चिह्नाः आधुनिकलेखनपद्धतौ एव सन्ति, पुरातनकाले नासन् इति युक्तमेव। अस्मिन् काले तु पठनसौकर्याय उपयुज्यन्ते इत्यपि सत्यम्। अतः लेखने दोषः इति न, किन्तु सर्वत्र लेखनीयम् इत्यपि न। विशिष्य तं दृष्ट्वा पूर्वरूपसन्धिः इति अभिज्ञानं तु नैव करणीयम्, यतोहि अवग्रहस्य उपयोगः केवलं पूर्वरूपसन्धौ एव न भवति। कदाचित् तु सवर्णदीर्घसन्धौ अपि अवग्रहस्य उपयोगं कुर्वन्ति। तत्र विद्यार्जनं, यत्र पूर्वम् अकारः आसीत्, विद्या अर्जनं, तत्र कदाचित् अवग्रहचिह्नं स्थापयन्ति। पूर्वं दीर्घः यदि आसीत्, विद्या आलयः इति, तत्र कदाचित् अवग्रहचिह्नद्वयम् अपि स्थापयन्ति। मुद्रितानि पुस्तकानि पश्यन्ति चेत्, विशिष्य श्लोकपुस्तकेषु बहुषु दृष्टमस्ति। एवं सवर्णदीर्घसन्धौ अपि पूर्वं विद्यमानम् अकारम्, आकारं वा सूचयितुमपि अवग्रहस्य प्रयोगः क्रियते, तत्र नैयत्यं नास्ति। So there is no definite rules on where it is used, where a single avagraha used, where a double avagraha is used, and so on. So it is usually dependent on the editor. Whoever is editing the book, he will adopt some standard and stick to it. As Vyakarana students, what we should know is this avagraha is just an indicator of a previously existing akara. If there is a double avagraha, it indicates that there was an earlier akara. That is all. Avagraha is not compulsory, and please don't identify Purva Rupa Sandhi going by the avagraha. Yadyapi eshu dineshu prayena sarvatra Purva Rupa Sandhau avagraha chihnasya upayogaha kriyate, tadadharena asmabhihi nirnayaha na kartavyah. यतः सर्वत्र उपयुज्यते इत्यपि नास्ति,
केवलं पूर्वरूपसन्धौ एव उपयोगः इत्यपि नास्ति। विशिष्य तत्र के वर्णाः सन्ति इति चेत् तत्र एतावन्तः एव वर्णाः सन्ति। सन्धौ कृते तत्र अकारः नास्ति, न उच्चार्यते न विद्यते, एकारः एव अस्ति। अतः अस्माकम् अभ्यासेषु अपि अवग्रहचिह्नं न भवति। सो सिम्प्ली बिकास् ऐ डोण्ट्, इट्स् अ वेरी ऑब्वियस क्लू तत्र न दीयते। अन्यत्रापि तद्विना वर्णानां ज्ञानम् अस्माभिः प्राप्तव्यम्। सो हरे अव हरेव इति रूपम्। समानरीत्या विष्णो अव, हे विष्णो माम् अव रक्ष इत्यर्थे ओकारः पूर्वपरयोः आदेशः भवति विष्णोव इति रूपम्। सो अग्ने अत्र अग्नेत्र, अग्ने इति पदान्ते एकारः ह्रस्व अकारे परे पूर्वरूपं भवति। रामो अपि रामोऽपि, ओकारः रामो इति पदान्ते ओकारः। सः ओकारः कथम् उत्पन्नः इति अग्रे विसर्गसन्धिप्रकरणे वयं जानीमः। इदानीं तु रामः इत्यर्थे पदान्ते तत्र ओकारः अस्ति, ह्रस्व अकारे परे पूर्वरूपं भवति। हरेव विष्णोव अग्नेत्र रामोऽपि इत्यादि सन्धिः अत्यन्तं प्रसिद्धः एव। उदाहरणान्यपि बहुत्र दृश्यन्ते काव्येषु। अतः अद्यतन गृहकार्यं सन्धिविभागः एवं सन्धियोजनम् इति। प्रश्नाः सन्ति, उत्तरं ददामि। कालः अस्ति, इतोपि 10 निमेषाः सन्ति। अतः मङ्गलं करोमि यदि गन्तुमिच्छन्ति गन्तुमर्हन्ति। प्रश्नाः तु बहवः सन्ति, उत्तरं दातुं प्रयते। येनाक्षरसमाम्नायमधिगम्य महेश्वरात् कृत्स्नं व्याकरणं प्रोक्तं तस्मै पाणिनये नमः। वाक्यकारं वररुचिं भाष्यकारं पतञ्जलिं पाणिनिं सूत्रकारं च प्रणतोऽस्मि मुनित्रयम्। नत्वा सरस्वतीं देवीं शुद्धां गुण्यां करोम्यहं पाणिनीयप्रवेशाय लघुसिद्धान्तकौमुदीम्। There is no equivalent avagraha in ikara or ukara. So why only in akara? किमर्थम् अवग्रहः प्रयुज्यते इत्यविषये तु ममापि नास्ति। वस्तुतः सन्धिदृष्ट्या तु न भवेद् इत्येव। कथञ्चित् सः रूढौ आगतः। So I do not actually know the background or how it originated or where. All I know that even in manuscripts as late as 17th or 18th century, we don't find avagraha very frequently, very rare. So, but in most of 19th century, 20th century, it has become more and more popular. Okay. If the avagraha is not there, I mean, whether avagraha is there or not there, hareva can be hara iva. Satyam, bahutra sandhishu tad bhavatyeva. Tatra hara iva va hare ava va iti chet tatra prasangam ashritya eva vaktavyam. अत्र तु किम् अवग्रहचिह्नं कदाचित् भवति, किन्तु तदाधारेण तु निर्णयः कर्तुं नैव शक्यते। भाषायां सर्वत्र वस्तुतः तत्र किं श्लेषालङ्कारः इति यत् उच्यते, तत्र श्लेषालङ्कारः द्विविधः, अभङ्गश्लेषः सभङ्गश्लेषः इति। तत्र सभङ्गश्लेषः इत्यस्य आधारशिला एव एवं सन्धीनां भिन्नरीत्या विभजनं कर्तुं शक्यते। अत एव भिन्नभिन्नरीत्या विभागं कृत्वा तत्र अर्थभेदः कल्पयितुं शक्यते। तत्र प्रायः ये कोविदपरीक्षाम् अधीतवन्तः प्रसिद्धानि उदाहरणानि सन्ति। सर्वदो माधवः पायात् सयो गङ्गाम् अदीधरत्,
सर्वदो माधवः इत्यत्र सर्वदा उमाधवः इत्यपि छेदः शक्यते। सर्वदो माधवः, सर्वदः माधवः इति। उमाधवः इत्युक्ते शिवः, माधवः इत्युक्ते कृष्णः। तत्तु संस्कृतभाषायाः वैशिष्ट्यमेव। सन्धयः भिन्नभिन्नरीत्या विभक्तुं शक्यन्ते। सामान्यव्यवहारे विवक्षाम् आश्रित्य अवगमनं भवति। काव्यादिषु तु एतदेव उपयुज्य तत्र चमत्कारः, श्लेषः इत्यादि कल्प्यते। Is avagraham used for the sake of meter? Not at all. Avagrahasya uchcharane न कोऽपि किं प्रभावः अस्ति। उच्चारणं तत्र ओकारः अस्ति, ओकारस्य उच्चारणं क्रियते। एकारः अस्ति चेत् एकारस्य क्रियते, तावदेव। अवग्रहस्य मात्रा कालः न भवति, सः वर्णः नास्त्येव। बेसिकली इट इज रिप्रेजेंटिंग अ नॉन एक्सिस्टेंट लेटर। उच्चारणे तत्र तस्य स्थानं नास्ति, छन्दसि मात्राकालः नास्ति, तत्र कोऽपि प्रभावः नास्ति। Okay, so you can forget avagraha and be fine. Okay, तत्र यथा अत्र दृश्यते कुत्रापि अवग्रहस्य उपयोगः न क्रियते, कर्तव्यमिति नास्ति. The only use of avagraha is sometimes it helps in ease of reading. That's all. And that is probably more because we are used to it rather than that it is necessary. How do we pronounce the avagraha? We don't pronounce the avagraha. Tadeva maya uktam. There is no pronunciation. There is no letter. There is nothing there to pronounce. Ha, re, va ityatra hakaraha, akaraha, rephaha, ekaraha, ekarottaram vakaraha eva asti. Uchcharayitum tatra varnaha eva nasti. यलोपवलोप प्रसक्तिरपि न भवति पूर्वरूपे सति। सत्यं, यत्र यकारः वकारो वा अस्ति तत्रैव प्रसक्तिः। अयादेशः अवादेशो वा भवति चेदेव लोपस्य प्रसक्तिः। यत्र तु अयादिसन्धिरेव न भवति तत्र लोपस्यापि प्रसक्तिः न। ऊकालोज्ह्रस्वदीर्घप्लुतः इत्यत्र प्लुतेन सन्धिः भवति किल इति। प्लुतस्य अचि परे सन्धिः न भवति, अन्यवर्णस्य प्लुते परे सन्धिः भवति. Right? So if the first letter is a pluta, like say if you have adau akaraha plutaha asti, tadanantaram akaraha asti chet अत्र सन्धिः न भवति। यतोहि यथा मया उक्तम्, अग्रे प्लुतस्य प्रकृतिभावः विधीयते, अतः प्लुतः तथैव श्रूयते। यदि तु आदौ सामान्य अकारः ह्रस्वः दीर्घः वा अस्ति, तदनन्तरं प्लुतः अस्ति, तत्र सन्धिः भवितुम् अर्हति। ऊकालोज्ह्रस्वदीर्घप्लुतः इत्यत्र तथैव कृतं। तत्र किमुक्तम्? उ आदौ ह्रस्वः दीर्घः आसीत्, उभयोः सन्धौ दीर्घः भवति। तस्य इदानीं प्लुतेन सह सन्धिं कुर्मः चेत् पुनः तत्र दीर्घः एव भवति, अकस्सवर्णे दीर्घः इत्यनेन। एवं सन्धिः भवति। भाषायां तु वस्तुतः एवं न दृश्यते. So this context where pluta is at the beginning of the para is not found in language. So यथा वयम् अग्रे पठामः, प्लुतः सर्वदा वाक्यस्य अन्ते भवति। वाक्यस्य टेः प्लुत उदात्तः इत्येव प्लुतविधानम् आरभ्यते. So at the beginning of the letter in normal language we will not have pluta. So such a sandhi is very rare. We will have it at the end. When there is a pluta at the end, when followed by something else, there is no sandhi. एतत् अग्रे विस्तरेणैव पठ्यते प्लुतस्य विषये। अस्तु, प्लुतस्य जन्म कथं भवति यथा मया उक्तम्, अग्रे पश्यामः।
Why is A looked at as ang and not as in dhatu? तत्र प्रयोगम् आश्रित्य भवति अत्र एकारं वयं इण् धातुः इति स्वीकुर्मः चेदपि तत्र इण् धातुत्वम् आश्रित्य वृद्धिः प्राप्नोति आङ् उपसर्गम् आश्रित्य पररूपं भवति तत्र परत्वात् पररूपमेव भवति इति सिद्धान्तः सिद्धान्तकौमुद्याम् अयं विषयः दृष्टः लघुसिद्धान्तकौमुद्यां तु नास्ति अतः इदानीम् अत्र तद्विषये अधिकं वक्तुं नेच्छामि यदि ज्ञातुमिष्यते तर्हि ईमेल् अथवा सन्देशं प्रेषयतु Avagraha is helpful in distinguishing the Uttarapada. Is, for example, Vidya or Avidya. Both are opposite in meaning. Satyam. Tatra tadrisha patana saukaryartham avagrahah kadachit upayujyate. Kintu tadeva. Yatha उक्तं तत्र बहुत्र एतादृशः सन्देहः भवति यदि अस्ति तर्हि तदुपयुज्य वयं सन्धिच्छेदं कर्तुं शक्नुमः किन्तु सर्वत्र तद् भवेदेव इति तु नियमः नास्ति अत्र होतॄणां वा होतॄणं वा गृहकार्ये इति वाट् इस् हियर् इस् करेक्ट् The question is hotrunam ityeva. Okay. Astu atra vayam sthagayamah. Agrima vargah shukravasare bhavishyati.